इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। सर्वकारेण 97,770,400,000,000 पृथ्वी विज्ञान योजनायाः क्रियान्वयनाय निर्णयः निर्णीतः। आरक्षि महानिदेशकानाम् आरक्षि महानिरीक्षकाणां च त्रिदिवसात्मकम् अखिल भारतीय सम्मेलनम् अद्य जयपुरस्थे राजस्थान अन्ताराष्ट्रिय केन्द्रे समनुष्ठितम्। प्रशासनेन संसूचितं यत् साम्प्रतं यावत् 91 कृष्णाङ्गाराणां साफल्येन सघोष विक्रयः जातः। भारतदेशः गतवर्षागतेन भूकम्पेन प्रभावितेषु नेपालदेशस्य जनपदेषु आधारभूत संरचनायाः पुनर्निर्माणार्थं नेपालाय $75 मिलियन् वित्तीयपुटकं दास्यति। अपि च महिलानां क्रिकेट प्रतिस्पर्धायां भारत ऑस्ट्रेलिया दलयोर्मध्ये 20-20 श्रृंखलायाः प्रथमा प्रतियोगिता अद्य नवी मुम्बय्याः डॉक्टर डी.वाई. पाटिल स्पोर्ट्स अकादमीति क्रिकेट क्रीडाङ्गणे भविष्यति। अथ वार्ताः विस्तरेण। सर्वकारेण 97,770,000,000 पृथ्वी विज्ञान योजनायाः क्रियान्वयनाय निर्णयः निर्णीतः। केन्द्रीय मन्त्रिमण्डलस्य अस्मिन् उपवेशने अद्य अयं निर्णयः स्वीकृतः। अस्यां योजनायां सम्प्रति 5 एव परियोजनाः सम्मिलिताः सन्ति। तासु वातावरण जलवायु अनुसंधान मॉडलिंग ऑब्जर्विंग सिस्टम्स एंड सर्विसेज ACR इति, सागरीय सेवाः, प्रौद्योगिकी संसाधनम्, अनुसंधान शिक्षा प्रशिक्षण आउटरीच इत्यादयः समाविष्टाः सन्ति। अस्याः पृथ्वी विज्ञान योजनायाः उद्देश्यं भूप्रणाली परिवर्तनयोः महत्वपूर्णान् संकेतान् उल्लिखितुं वातावरणस्य, सागरस्य, भूमण्डलस्य, हिममण्डलस्य अपि च पृथिव्याः दृढतरभागस्य अवलोकनमस्ति। आरक्षि महानिदेशकानाम् आरक्षि महानिरीक्षकाणां च त्रिदिवसात्मकम् अखिल भारतीय सम्मेलनम् अद्य जयपुरस्थे राजस्थान अन्ताराष्ट्रिय केन्द्रे समनुष्ठितम्। औद्घाटनिके सम्मेलनेऽस्मिन् गृहमन्त्री अमित शाहः उपस्थितः आसीत्। एतस्मिन् सम्मेलने सांगणिक अपराध आरक्षि प्रकरणेषु प्रौद्योगिकी, आतंकवादः, प्रतिकूल समाह्वानानि, कारावास संशोधन सादृशेषु विषयेषु गभीरा चर्चा जाता। उपवेशनावधौ राष्ट्रिय सुरक्षा परामर्शदः वरिष्ठाधिकारिणश्च आगमिष्यन्ति इति उच्यते। 80 आरक्षि अधिकारिणः विभिन्नानि अभिकरणानि च भागं भजिष्यन्ति। अत्रावसरे प्रधानमन्त्री नरेन्द्र मोदी अपि अद्य जयपुरं सम्प्राप्स्यति। असौ अद्यैव सायंकाले भाजपेति दलस्य राज्यमुख्यालये दलस्य नेतृभिः साकम् उपवेशनस्य अध्यक्षतां करिष्यति। प्रशासनेन संसूचितं यत् साम्प्रतं यावत् 91 कृष्णाङ्गाराकराणां साफल्येन सघोष विक्रयः जातः। सम्बद्ध मन्त्रालयेन निगदितं यत् 6 वाणिज्यिक आकरैः पूर्वमेव कृष्णाङ्गारोत्पादनं समारब्धम्। अन्ये च आकराः अग्रिमेषु मासेषु स्वीयोत्पादनं समारप्स्यन्ति। ध्यातव्यं वर्तते यत् 20-20 वर्षे प्रधानमन्त्रिणा नरेन्द्र मोदिना विहितायाः पारदर्शी अन्तर्जालीय सघोष विक्रय प्रणाल्याः साहाय्येन मन्त्रालयेन सघोष विक्रयस्यास्य 7 चरणानि साफल्येन सम्पूरितानि। सघोष विक्रय आकरेभ्यः कृष्णाङ्गार खनिजेन उत्पादेन सह 33,000 कोटि रूप्यकाणां वार्षिक राजस्व प्राप्तेरपि अनुमानं प्रख्यापितम् अस्ति। मन्त्रालयेन इदमपि ख्यापितं यत् अनेन सघोष विक्रयेण 3 लक्षं वृत्त्यवसराः सृजिताः भविष्यन्तीति। विदेशमन्त्री डॉक्टर सुब्रह्मण्यम जयशंकरः उक्तवान् यत् भारतदेशः गतवर्षम् आगतेन भूकम्पेन प्रभावितेषु नेपालदेशस्य जनपदेषु आधारभूत संरचनायाः पुनर्निर्माणार्थं नेपालाय $75 मिलियन् वित्तीयपुटकं दास्यति। डॉक्टर जयशंकरः नेपालदेशे 15-20 वर्षे आगते भूकम्पे
जातहानेः प्रतिपूर्त्यानन्तरं तस्योद्घाटनप्रसङ्गे काठमाण्डुस्थे त्रिभुवन विश्वविद्यालये भाषमाणः आसीत्। अवसरेऽस्मिन् नेपालदेशस्य विदेशमन्त्री NP सौदः अपि आसीत्। अस्यां परियोजनायां केन्द्रीय पुस्तकालयः अथ च काठमाण्डौ समारब्धाः अन्याश्च योजनाः सन्ति। एतेषाम् उद्घाटनकाले द्विपक्षीय सम्बन्धविषये ब्रुवन् श्री जयशंकरः अवोचत् यत् गतेषु कतिपयवर्षेषु विभिन्नक्षेत्रेषु महत्वपूर्णप्रगत्या सह भारत-नेपालयोः सम्बन्धः वास्तविकतया परिवर्तितोऽस्ति इति। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.news-on-air.gov.in इत्यत्र अथ न्यूज ऑन AIR चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। उपराष्ट्रपतिना जगदीप धनखड़ेन उक्तं यत् NCC इत्यस्य वटवः युवभ्यः गतिशीलतायाः प्रतीकभूताः सन्ति। एते युवानः संघटनस्य स्थापितानुशासनमपि प्रदर्शयन्ति। अद्य दिल्ल्याः कैंटाख्य क्षेत्रे अस्य वर्षस्य गणतन्त्रदिवसस्य सन्नद्धतायै एकत्रितभूतानां छात्रसैनिकानां शिबिरं सम्बोधयन् श्री धनखड़ः उक्तवान् यत् राष्ट्रिय कैडेट कोर इत्यस्य युवानः समयानुशासनबद्धाः, कर्तव्यनिष्ठाः, दृढश्रमयुताश्च भवन्तीति। अद्य पश्चिम बंगालस्य उत्तर 24 परगना जनपदस्य संदेशखाली स्थले शेख शाहजहां इत्येतस्य गृहे सहसान्वीक्षणाय गते प्रवर्तन निदेशालयस्य एकस्मिन् दले स्थानीयजनैः आक्रमणं कृतम्। ध्यातव्यं विद्यते यत् शेख शाहजहां इत्येतः तृणमूल कांग्रेस संदेशखाली प्रखण्डस्य अध्यक्षो वर्तते। एषः जनपद परिषदः कर्माध्यक्षपदे अपि कार्यरतो विद्यते। दलेन सह अर्धसैन्यबलानां सैनिकाः आसन्। तेषां सहयोगेन जनाः नियन्त्रिताः जाताः। प्रवर्तन निदेशालयः PDS प्रकरणस्य अन्वेषणाय तत्र शेख शाहजहां इत्यस्य गृहे सहसान्वेषणाय गतः आसीत्। संजाते आक्रमणे निदेशालयस्य 2 जनौ 3 वार्ताहराश्च व्रणिताः जाताः। अस्याः दुर्घटनायाः भर्त्सनां कुर्वन् केन्द्रीय मन्त्री निशीथ प्रामाणिकः अवोचत् यत् कोऽपि शासकीय निरीक्षण प्रभागः कार्यदायित्वं निर्वहनं कुर्वन् भवति चेत् तस्मै रक्षादानस्य दायित्वं राज्य प्रशासनस्य भवतीति। प्रसङ्गस्यास्य निन्दा अधीर रञ्जनेनापि कृता। राजस्थान राज्ये श्री गंगानगर जनपदस्य करणपुर विधानसभा आसने कश्चित् कालपूर्वं यावत् मतदानं प्राचलत्। मतदानं प्रातः 7 वादनतः सायं 6 वादनं यावत् अभवत्। 40,000-2 लक्षं मतदातारः 12 प्रत्याशीनां भाग्यनिर्णयं कुर्वन्तः सन्ति। ध्येयं वर्तते यत् कांग्रेस प्रत्याशिनः गुरुमीत सिंह कूनरस्य निधनानन्तरं करणपुर विधानसभायाः इदम् आसनं रिक्तं जातमस्ति। मतगणना च सोमवासरे भविष्यतीति उच्यते। अस्य मासस्य 29 दिनाङ्के समायोज्यमानाय प्रधानमन्त्रिणः मोदिनः परीक्षा पे चर्चा इत्यस्य 7म संस्करणाय माई-गॉव इति पटले साम्प्रतं यावत् 1 कोट्यधिकानि पञ्जीकरणानि सञ्जातानि सन्ति। शिक्षा मन्त्रालयेन एकस्मिन् विज्ञप्तौ उक्तं यत् वर्षेऽस्मिन् पारस्परिक संवादात्मके कार्यक्रमे 4,000 प्रतिभागिनः प्रधानमन्त्रिणा सह चर्चां विधास्यन्ति। मन्त्रालयानुसारि कार्यक्रमोऽयं प्रगति मैदानस्थे भारत मण्डपे समायोजयिष्यते। प्रतिभागितायै प्रतिस्पर्धैका छात्रेभ्यः, शिक्षकेभ्यः, अभिभावकेभ्यश्च आयोजिता वर्तते। महिलानां क्रिकेट स्पर्धायां भारत ऑस्ट्रेलिया दलयोर्मध्ये 20-20 त्रिस्पर्धात्मिकायाः श्रृंखलायाः प्रथमा प्रतियोगिता अद्य नवी मुम्बय्याः डॉक्टर DY पाटिल स्पोर्ट्स एकेडमी क्रिकेट क्रीडाङ्गणे भविष्यति इति वार्ताः।